श्रीपादुकासहस्रं चित्रपद्धतिः श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। प्रतिष्ठां सर्वचित्राणां प्रपद्ये मणिपादुकां विचित्रजगदाधारः विष्णुर्यत्र प्रतिष्ठितः शृणुते पादुके चित्रं चित्राभिर्मणिभिर्विभोः युगक्रमभुवो वर्णान् युगपद्वहसे स्वयं सुरासुरार्चिता धन्या तुङ्गमङ्गलपालिका चराचराश्रिता मान्या रङ्गपुङ्गवपादुका पद्मेव मङ्गलसरित् पारं संसारसन्ततेः दुरितक्षेपिका भूयात् पादुकारङ्गभूपतेः अनन्यशरणः शीतन् अनन्तक्लेशसागरे चरणं चरणत्राणं रङ्गनाथस्य संश्रये प्रतिभायाः परं तत्त्वं बिभ्रति पद्मलोचनं पश्चिमायामवस्थायां पादुके मुह्यतो मम यामश्रयति यां धत्ते यैनयात्याययाच्छया यास्यमानाय यैवान्या
यास्यमानाययैवान्या सा मामवतु पादुका सा मामवतु पादुका सा मामवतु पादुका चर्यानः सौरिपादुत्वम् चर्यानः सौरिपादुत्वम् चर्यानः सौरिपादुत्वम् प्रायश्चित्तेष्वनुत्तमा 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 निवेश्यसे ततः सद्भिः निवेश्यसे ततः सद्भिः निवेश्यसे ततः सद्भिः प्रायश्चित्तेष्वनुत्तमा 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 रामपादगता भासा रामपादगता भासा रामपादगता भासा सभाता गतपामरा सभाता गदपामरा सभाता गदपामरा कादुपानञ्चकासह्या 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 ह्यासकाञ्चनपादुका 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 बाडाघाळीज्याठतुच्छे बाडाघाळी झाटतुच्छे बाडाघाळी झाटतुच्छे गाथापानाय पुल्लके गाथाभानाय फुल्लके गाथाभानाय फुल्लके समाधौ सडजिच्छूडाम् समाधौ षडजिच्चूडां समाधौ षडजिच्चूडां वृणोषि हरिपादुके वृणोषि हरिपादुके वृणोषि हरिपादुके कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।